मित्रों और साथियों, मेरे इस चैनल हंसी खुशी के अड्डे पर आप सबका स्वागत है, जहां मैं श्री कृष्ण के द्वारा गाई हुई इस अमृतमय गीता का संस्कृत में पाठ आप सबके लिए लेकर आया हूं। इसे मेरे साथ गाना है, अपने घर के बच्चों को इस पाठ को चलाकर उनको याद कराना है। ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति देवैस्तवे वेदे साङ्गपदक्रमोपनिषदे गारयन्ति यं सामगा ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुषुरासुरगणा देवाय तस्मै नमः। ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता महात्म्यम्। गीता शास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णु पदं वाप्नोति शोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायाम परस्य च न विसन्ति हि पापानि पूर्वजन्म कृतानि च मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बसे स्नानं संसारमलनाशनं। गीतासु गीता कर्तव्या किमन्ये शास्त्रविस्तरे या स्वयं पद्मनाभस्य मुखपद्माद्विनिसिता भारतामृत सर्वस्वं विष्णुवक्त्राद्विनिसितं। गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दुग्धा गोपालनंदन पार्थो वत्स सुधीर्भुक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रं देवकी पुत्र गीतमेको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्मापेकं तस्य देवस्य सेवा। वसुदेवं सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता प्रथमो अध्याय। धृतराष्ट्र उवाच परं क्षेत्रे कुरुक्षेत्रे संवेतायुत्सव मामका पाण्डवाश्चैव किं कुर्वत् संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यतां पाण्डुपुत्राणामाचार्यमहती च मूं व्यूढां तु पदपुत्रेण तव शिष्येण धीमता अत शूरा महेश्वासा भीमार्जुन समायुधि युधानो विराटस्य द्रुपदस्य महारथः धृष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् पुरुजित् कुन्तिभोजस्य शैब्यस्य नरपुङ्गवः युद्धामन्युश्च विक्रान्त उत्तमोजास्य वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कृष्णश्च कृपश्च समितिञ्जय अश्वत्थामा विकर्णश्च सौमदस्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता नानाशस्त्रहरणा सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं दिदमे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागं वस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजनयन् हर्षं कुर्विद्ध पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान् ततः शङ्काश्च भैर्यश्च प्रणवान् गोमुखा स सेवा भय हनियन्तः स शब्दस्तमुलो अभवत् ततः स्वते हरिवृत्ते महति शयनन्दने स्थितो माधव पाण्डवश्चैव देव्यो शङ्खो प्रदध्मुत पादगन्धं ऋषिकेशो देवदत्तं धनञ्जय पौण्ड्रो दद्मो महाशङ्खं भीमकर्मावृकोदर अनंत विजयं राजा कुन्तीपुत्रो युधिष्ठिर नकुल सहदेवश्च सुगौस मणिपुष्पको काश्यश्च परमेश्वास शिखण्डी च महारथः दृष्टिदुम्नो विराटश्च सात्विकीश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वश पृथिवीपते सौभद्रश्च महाबाहो शङ्खान् दद्मो पृथक् पृथक् स घोषो धातृराष्ट्राणां हृदयानि विदारयः तपश्च पृथिवीं चैव तुमुलोभिर्नादयन् अद्भवस्थितान् दृष्ट्वा धातृराष्ट्रान् कपिध्वज प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डव ऋषिकेशं तदा वाक्यमिदमाह महीपते। अर्जुन उवाच सेनयोरुभयो मध्ये रथं स्थाप्य मे अच्युत यावदित्तान् निरीक्षेऽहं युद्धकामान् अवस्थितान् कैमर्या सह योद्धव्यमस्मिन् रणसमुद्यमे
यो दश्यमानानवेक्षे अहं य एते अत्र समागता धातराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयो मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् संवेदान् कुरुनिति। तत्र पश्यत् स्थितान् पार्थ पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् स्वदश्चैव सेनयोरुभयोरपि तान् च वीक्ष्य स कौन्तेय सर्वान् बन्धून् अवस्थिता कृपया पर्याविष्टो विसिदन् मद्दमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं सजनं कृष्ण युयुत्सं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संत्रस्ते हस्तात् प्रकचैर्पदय्यते न च शक्नोमि स्थातुं रमतीव च मे मन निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा सजन्माहवे न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगे जीवितेन वा येषामर्थे काञ्चितं नो राज्यं भोगा सुखानि च त इमे अवस्थिता युद्धे प्राणास् त्यक्त्वा धनानि च आचार्य पितरा पुत्रा तथैव च पितामहा मातुला प्रसुरा पौत्रा श्याला सम्बन्धनस्तदा एतान् हन्तुमिच्छामि गन्तुमपि मधुसूदन अपि त्रैलोक्य राज्यस्य हेतो किं नो मही कृते निहत्य धातराष्ट्रान् क्या प्रीति स्या जनार्दन पापमेवाश्रये दश्मान् हत्वेताना तथाविमे तस्मान्नार्हा वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः साम्बाधव यद्यपि ते न पश्यन्ति लोभे चेत् स क्लक्षयति तं दोषं मित्रदोहे च पातकं कथं न गेयमस्माभिः पापादस्मान् निवर्तितं कुलक्षय कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातना धर्मे नष्टे कुलं कृतस्नं धर्मो अभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वा स्नेहः जायते वर्णशङ्कर शङ्करो नरकायेव कुलज्ञानां कुलस्य च पतन्ति पितरो योषा लुप्तपिण्डोदकक्रिया दोषे रीते कुलज्ञानां वर्णशङ्करकारके उत्सादन्ते जातिधर्मा कुलधर्माश्च शाश्वता उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके अनियतं वासो भवत्यनुशुश्रम अहो भवत् महत्पापं कर्तुं व्यवसिता वयं यद्राज्य सुखलोभेन हन्तुं स्वजनमुद्यता यदि माम प्रतीकाराम शस्त्रं भ्रष्टपाणय धातराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत्। संजय उवाच एवमुक्त्वा अर्जुनः सङ्ख्ये रथोपस्थोपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानस। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमो अध्याय। श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम। ओम वसुदेवं सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। और द्वितीय अध्याय। संजय उवाच तं तथा कृपयाविष्टमश्रुपूर्णाकुले क्षणं विसिदन्तमिदं वाक्यमुवाच मधुसूदनः। श्रीभगवान् उवाच कुतस्त्वा कश्मलमिदं शिसमे समुपस्थितम् अनार्यदुष्टम स्वर्गम कीर्तिकरमर्जुन क्लैब्यमासमगमः पार्थ नेतत्त्वयुपपद्यते शुद्रं हृदय दौर्बल्यं तत्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजाहारवरिसूदन। गुरून् हत्वा हि महानुभावः श्रेयो भोक्तुं वैक्षमपि इह लोके हत्वार्थकामास्तु गुरुनिहेव भुञ्जीय भोगान् रुधिर प्रतिग्धान् न च तदुज्ञा कतरन्नो गरीयो यद्माजये वा यदि वा नो जयेयुर्यामेव हत्वा न जिजीविषामस्ते अवस्थिता प्रमुखे धातराष्ट्रा कार्पण्यदोषे प्रैतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेता यच्छ्रेयसा निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिनां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनिद्या दक्षोकमुक्षो सन्मिन्द्रियाणाम् अवाप्य भूमा वसपत्नमिद्धं राज्यं सुराणाम् अपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप न युत्स्यति गोविन्द मुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेश प्रसन्नेव भारत सेनयोरुभयो मध्ये विसिदन्तमिदं वच। श्रीभगवानुवाच अशोच्यानं वचोजस्त्वं प्रज्ञावादाश्च भासते गतासु निगतासुश्च नानुशोचन्ति पण्डिता न त्वेवाहं जातु न सम्मत्वं मे जनाधिपा न चैव न भविष्यामः सर्वे वैमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तर प्राप्ति धीरस्तत्र न मूयते
मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदा आगमा पायिनो नित्यास्तांस्ततिक्षस्व भारत यं यिनोवति थे पुरुषं पुरुषर्षभ सं दुःख सुखं धीरं सोऽमृत्याय कल्पते नासतो विद्यते भावो महाभावो विद्यते सत उभयोरपि दिष्टो अन्तस्त्वन्नोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्यवश्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यशोक्ता शरीरिण अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत येनं वेति हन्तारं यश्चैनं मन्यते हतम् उभतो न विजानीतो नायं हन्ति न हन्यते न जायते मृते वा कदाचि नायं भूत्वा भविता वा न भूय अजो नित्य शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं येन नजमव्ययं कथं स पुरुषः पार्थकं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो अपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावक न चैनं क्लेदयन्त्यापो न शोष्यति मारुत अछेद्योऽयं दायोऽयं क्लेद्योऽशोष्य एव च नित्यः सर्वगतः स्थाणुर्चलोऽयं सनातन अव्यक्तोऽयं चिन्त्योऽयं विकारोऽयम् उच्यते तस्मादेवं विदित्वेनं नानुशोचितुमर्हसि अच्छेनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवे मृत्युध्रुवं जन्म मृतस्य च तस्माद् परिहारे अर्थेन त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत व्यक्तनिधनान्येव तत्र का परिदेवन आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चेन मन्यः शृणोति श्रुत्वा फेनं वेद न चैव कश्चित् देहि नित्यं वद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्मादि उद्दाक्ष्यस्य क्षत्रियस्य न विद्यते यदृच्छा चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमेदिशम् अच्छेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापं वापस्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययां सम्भावितश्च चाकीर्ति मरणात् तिरिच्यते भयादनादिपर्तं नश्यन्ति त्वां महारथा येषां शतं बहुमतो भूत्वा यास्यशिलागवम् अवाच्यवादाश्च बहुन् वदिष्यन्ति तवाहिता निन्दस्तत्त्वसामर्थ्यं ततो दुःखतरं नु किम् अतो वा प्राप्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चय सुखे दुःखे समे कृत्वा लाभालाभो जया जयो ततो युद्धाय युज्यस्व नैवं पापं वापस्यसि एषा ते भूता सांख्ये बुद्धियोगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहा विक्रमाशु अस्ति प्रत्यवायो न विद्यते स्वल्पं पश्य धर्मस्य त्रायते महतो भयाद् व्यवसायात्मिका बुद्धिरेकेह कुरुनन्दन बहुशाखायनन्ताश्च बुद्धयो विशालिनाम् यामिमां पुष्पितां वाच प्रवदन्त विपश्चिता भेदवादर्ता पार्थ नान्यदस्तीति वादिन कामात्मा स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगेश्वर्य गतिं प्रति भोगेश्वर प्रसक्तानां तवाप्लहे चेतसां व्यवसायात्मिका बुद्धि समाधो न विधीयते त्रैगुण्य विषया वेदानि स्त्रीगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योक्ष्यमे आत्मवान् यावानर्थयुदपाने सर्वतः सम्प्लुतो दुःखे तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानते कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्भूर्माते सङ्गोऽस्य कर्मणि योगस्थः कुरु कर्माणि संयम त्यक्त्वा धनानि च सिद्धयो समो भूत्वा समत्वं योगो उच्यते दूरेण यावरं कर्म बुद्धियोगा धनञ्जय बुद्धो शरणमन्विच्छ कृपणा फल हेतवे बुद्धियुक्तो जहाति है वे सुकृत तस्माद् योगाय युज्यस्व योग कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ता पदं गच्छन्ति नामयम् यदा ते मोहकलिलं बुद्धिव्यक्तितरिष्यति तदा गन्तासि निर्वेदं श्रोतवश्य श्रुतस्य श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगं वापस्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितिः किं प्रभासेत किमासीत व्रजेत किं श्रीभगवानुवाच प्रयाति यदा कामान् सर्वान् पार्थमनुगतान् आत्मन्येवात्मनः तुष्टः स्थितप्रज्ञस्तदुच्यते दुःखेष्वनुद्विग्नमनः सुखेषु विगतस्पृहः वीतरागभयक्रोधः इति धीर्मुनिरुच्यते
यह सर्वत्रानभिस्नेह सतत प्राप्य शुभाशुभम नाभिनन्दति नाद्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संवर्ते चायं गुरुमंगानि विसर्वश इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवस्वमिव स्वप्यस्य परं दृष्ट्वा निवर्तते यतो यापि कौन्तेय पुरुषस्य विपश्चित इन्द्रियाणि प्रमाथीनि हरन्तिं प्रसभं मन तानि सर्वाणि संयम्य युक्त्वा आसीत् मत्परो वशे यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायते विषयान् पुंसः सङ्गस्त्रेषुपजायते सङ्गात् सञ्जायते कामः कामः क्रोध विजायते क्रोधा भवति सम्मोहः सम्मोहः स्मृतिविभ्रम स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तेस्तु विषयानिन्द्रियैश्चरन् आत्मवश्ये विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो यासु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां विचरताम् यन्मनो अनुविधीयते तदस्य हरति प्रज्ञां वायुना वमिमांसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुने आपूर्यमाणा वचना प्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमाश्चरति निःस्पृह निर्ममो निरहंकार स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिपार्थ नैनं प्राप्य विमुह्यति स्थित्वा सामन्तकाले ब्रह्म निर्वाणमिच्छति ओम तत्सेति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे सांख्य योगो नाम द्वितीयो अध्याय। श्री कृष्ण शरणं मम श्री कृष्ण शरणं मम श्री कृष्ण शरणं मम। ओम वसुदेवं सुतं देवं कंस चाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अर्जुन उवाच तृतीयोऽध्याय ध्यायसि चेत् कर्मणस्ते मता बुद्धिः जनार्दन प्रत्येकं कर्मणि घोरे मां नियोजयसि केशव रामसेनैव वाक्येन बुद्धिं मोहसीव मे तदेकं वद निश्चित्य येन श्रेयो अहमाप्नुयाम्। श्रीभगवान् उवाच लोके अस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भः नैष्कर्म्य पुरुषो श्रुते न च सन्न्यसनादेव सिद्धिं समति गच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्म कृते कार्यते यावश्य कर्म सर्व प्रकृतिजै गुणे कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्त्विन्द्रियाणि मनसा नियम्यार्भते अर्जुन कर्मेन्द्रिय कर्मयोगमशक्तः स विशिष्यते। एतं कुरु कर्मत्वं कर्मजायो कर्मणः शरीरात्रापि चेतेन प्रसिद्धयेत कर्मणः यज्ञार्थात् कर्मणो अन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। तयज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेकस्विस्य देवमे ससोऽस्तित्व षट्कामदुःख देवान् भावयतानेन ते देवा भावयन्तु परस्परं भावयन्तः श्रेयं परं वा पश्यथ इष्टान् भोगान् वो देवा दास्यन्ते यज्ञ भाविता ते देतान् पदायेभ्यो ये भुङ्क्तेन स्तेन एव सह यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्बिषे भुञ्जते ते जगं पापा ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् अन्न सम्भव यज्ञात् भवति पर्जन्यो यज्ञ कर्म समुद्भव कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रे नानुवर्तयति हय आघायुरिन्द्रियः रामो मोघं पार्थ स जीवति यस्वात्मरतिरेव सदात्मेति पश्यमानव आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मात् सक्तः सततं कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव संसिद्धो नास्तथा जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति शिष्टः सतद्देवेतरो जनः स प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवात्तं वार्तव्यं वर्त एव च कर्मणि यदि आयं न वर्तेयं धातु कर्मण्यतं यत् मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदेव मे लोकान् कुर्यां कर्म चेदहं शङ्करस्य च कर्ता सामुपहन्यामि महाप्रजा सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यादिदास्तथा सक्ताश्कीर्षु लोकसंग्रहम् न बुद्धिवेदं जनयेत् ज्ञानानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्
प्रकृति क्रियमाणानि गुणे कर्माणि सर्वश अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तो महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृति गुण सम्मूढ़ा सज्जन्ते गुणकर्मसु तान् कृतस्न विदो मंदान् कृतस्न भिन्न विचालो मयि सर्वाणि कर्माणि विषम्यास्यादात्मचेतसा निराशी निर्ममो भूत्वा युध्यस्व विगतज्वरे ये निमत्मिदं नित्यमनुतिष्ठन्ति मानवः श्रद्धावन्तो अंसूयन्तो मोक्ष्यन्ते ते अपि कर्मभिः ये केचिदभ्य श्रूयन्तो नानुतिष्ठन्ति नैमतं सर्वज्ञान विमूढास्तान् विधिनष्टान चेतसे सद्यसं चेष्टते स्वस्य प्रकृति ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इंद्रियस्यार्थे रागद्वेषो व्यवस्थितो त्योनवस्मागच्छेतो याश्च परिपन्थिनो श्रेयान् स्वधर्मो विगुणः परधर्मात् सुनिश्चितः स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अत्केन प्रयुक्तोऽयं पापं चरति पुरुषः निच्छन्नपि वासनेय बलादिव नियोजितः श्रीभगवानुवाच कामये स क्रोधे स रजोगुणो समुद्भव महाशनो महापापमा विद्येनमिह मेरुणम् धूमेनावेदे वह्निं यथा दर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेनोदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणः कामरूपेण कौन्तेय दुष्पूर्वयानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते इत्येवं विमोहयत्येष ज्ञानमावृत्य देहिनाम् तस्मात् निमेयानि यादोनियं या भरतर्षभ पाप्मानं प्रजहीयनं ज्ञान विज्ञान नाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनसस्तु परा बुद्ध्यो बुद्धि परतस्तु स एवं बुद्धि परं बुद्ध्वा संसभ्यात्मानम् आत्मना देहि शत्रुं महाबाहु कामरूपं दुरासदम् ओम तस्सेति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम। वसुदेवं सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। चतुर्थोऽध्याय। श्रीभगवान् उवाच इवं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान् मन्वे प्राह मनुरीक्ष्वाकवे अब्रवीत् एवं परम्परा प्राप्तमिमं राजर्षयो विदुषकाले नेह महता योगो नष्ट परन्तप स एवायं मया ते यद्योग प्रोक्त पुरातन भक्तोऽसि मे सखा चेति रहस्यं यो तदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वत कथमे तद्विजानीयां तमादौ प्रोक्तवानिति। श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानां ईश्वरोऽपि सन् प्रकृतिं स्वामदिष्टाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय चतुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनः जन्म नैति मामेति सो अर्जुन। वीतराग भयक्रोधा मन्मयामाविपाश्रिता बहु ज्ञान तपसा पूता मद्भावमागता ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् ममर्थमानुवर्तन्ते मनुष्या पार्थ सर्वशः काञ्चन्त कर्मणां सिद्धिं यजन्त इह देवता क्षिप्रं हि मानुषे लोके सिद्धि भवति कर्मजा चातुर्वर्ण्यं मया शिष्टं गुणकर्म विभागश तश्च कर्तारमपि मां विद्य कर्तारमप्यहम् न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति मां यो विजानाति कर्मभिन्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मेव तस्मात् त्वं पूर्वे पूर्वतरं कृतं किं कर्मेति कवेऽप्यत्यमोहिता तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणि बोद्धव्यं बोद्धव्यं च विकर्मण अकर्मणश्च बोद्धव्यं येन कर्मणो गति कर्मण्यकर्म य पश्येत् कर्मणि च कर्मय स बुद्धिमान् मनुष्येषु स युक्तः कृष्ण कर्मकृत यस्य सर्वे समारम्भा काम संकल्प वर्जिता ज्ञानाग्निदग्ध कर्माणं तमाहु पंडितं बुधा तत्त्वा कर्मफला संगं नित्यतृप्तो निराश्य कर्मण्यभिः प्रवृत्तोऽपि नैव किञ्चित् करोति स निराश्रियत चित्तात्मा त्यक्त सर्व परिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदिच्छालाभ संतुष्टो बन्धातीतो विमत्सर समसिद्धावसिद्धो च कृत्वापि न निबध्यते वत्संवश्य मुक्तस्य ज्ञानावस्थितचेतस यज्ञायाचरत कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हवि ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मेव तेन गन्तव्यो ब्रह्म कर्म समाधिना देवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नापरे यज्ञं यज्ञेनैवोपजीवति श्रुतादीन्द्रियाणि अन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नो जुह्वति ज्ञानदीपिते द्रव्य यज्ञास्तपो यज्ञा योग यज्ञास्तथा परे स्वाध्याय ज्ञान यज्ञाश्च यथया संसिता व्रता
अपाने जुगति प्राणं प्राणे प्राणं तथा परे प्राणापानगतिरुद्ध्वा प्राणायाम परायण अपरे नियताहारा प्राणे प्राणेषु जुगति सर्वे अप्येते यज्ञवितो यज्ञशपित कल्मषा यज्ञशिष्टामित विवेयान्ति ब्रह्म सनातनं नायं लोको असत्य यज्ञस्य कुतोऽन्य कुरु सत्तम एवं बहुविधा यज्ञा तथा ब्रह्मणो मुखे कर्मज्ञान विदितान् स्वान् एवं ज्ञात्वा विमुच्यते श्रेयान् द्रव्यमयाद् ज्ञान यज्ञ परं तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विधि प्रणिपातेन परिप्रश्नेन सेवया उद्देक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः जयज्ञात्वा न पुनर्मोहमेवं या शशि पाण्डव येन भूतान्यशेषेण दक्षशामन्नथो मयि अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजनं सन्तरिष्यसि यथेदांसे समुद्रोऽग्नि भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा नहि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत्स्वयं योग संसिद्ध कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियो ज्ञानं लब्ध्वा परां शान्तिम् अच्छिरेणाधिगच्छति अज्ञश्च श्रद्धानाश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योग संन्यस्त कर्माणि ज्ञान संचिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय स्मृतिज्ञान सम्भूतम् इतस्तं ज्ञानासिनात्मना क्षिप्तज्ञानं संशयं योगेनातिष्ठो तिष्ठ भारत। ओम तत्सदिति श्रीमद्भगवद गीता उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे ज्ञान कर्म संन्यास योगो नाम चतुर्थो अध्याय। श्री कृष्ण शरणं मम श्री कृष्ण शरणं मम श्री कृष्ण शरणं मम। ओम श्री परमात्मने नमः। पंचमो अध्याय। अर्जुन उवाच संन्यासं कर्मणामेष्ण पुनर्योगं च संसचि यच्छ्रेयतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्री भगवान् उवाच संन्यासः कर्मयोगस्य निःश्रेयस्करावुभो तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते ज्ञेयः नित्य संन्यासी येन देष्टि न काङ्क्षति निर्बन्धो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ये पृथग्बाला प्रवदन्ति न पंडिता एकं पया स्थितः शम्य गुह्यो विन्दते फलं यत् सांख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुम योगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। युक्तो विशुद्धात्मा विजितात्मा जितेन्द्रिय सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किंचित् करोमीति युक्तो मन्येत तत्त्वितः पश्यन् शृण्वन् स्पृशन् भिन्न सन्गच्छन् स्वपन् स्वसन् कल्पन् विसृजन् गृह्णन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् अमान्यधाय कर्माणि संयम त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिमाम्बसा पापेन मनसा बुद्ध्या केवलेन्द्रियैरपि योगिनः कर्म कुर्वन्ति संयम त्यक्त्वा आत्मशुद्धये युक्तो कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्नसास्ते सुखं वशी न भक्त्वारे पुरे देहि नैव कुर्वन्न कार्यन् न तत्प्रन्न कर्माणि लोकस्य सिद्धि प्रभुः कर्मफल संयोगं स्वभावस्तु प्रवर्तते नार्ते कश्चित् पापं न चैव सुकृतं विभु अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानिनः तु तज्ज्ञानं येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाश्यति तत्परम् तद्विद्यस्तदात्मानः सतनिष्ठा सत्परायणः गच्छन्ते पुनरावृत्तिं ज्ञाननिर्धूत कल्मषा विद्या विनय सम्पन्ने ब्रह्मणे गविहस्तिनि शुनिष्वैव शपाके च पंडिता समदर्शिना इह वितर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि स्थितः न प्रियस्य प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शे स्वशक्तात्मा विन्दतात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यान्तवन्तः कौन्तेय न तेषु रमते बुध शक्नोति है वै सोढुं प्राक्शरीर विमोक्षणात् काम क्रोधोद्भवं वेगं स सुखः स सुखी नर सुवन्तः सुखवन्तः रामस्थान्तः ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतो अधिगच्छति लभन्ते ब्रह्मनिर्वाणं लिखिय क्षीणकल्मषा छिन्नद्वेधा यथात्मान् सर्वभूतहिते रता काम क्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शा कृत्वा बहिर्बाह्या चक्षुषैवान्तरे भ्रुवो प्राणापानो समो कृत्वा नासाभ्यन्तरचारिणो यतेन्द्रिय मनोबुद्धि विनिर्मोक्ष परायण विगतेच्छा भय क्रोधो यः सदा मुक्त एव स भोक्तारं यज्ञतपसां सर्वलोक महेश्वरं द्रुहिदं सर्वभूतानां ज्ञात्वा मां शान्तिमिच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमो अध्याय। श्री कृष्ण शरणं मम श्री कृष्ण शरणं मम श्री कृष्ण शरणं मम। ओम श्री परमात्मने नमः। षष्ठो अध्याय। श्री भगवान् उवाच अन्नासित कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विधि पाण्डव न सत्यसङ्कल्पो योगी भवति कश्चन आरूढ मुनर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसंकल्प सन्यासी योगारूढस्तदुच्यते उद्धरेदात्मनात्मानं नात्मानं वसादयेत् आत्मैव यात्मनोरबन्धुरात्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः नात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्
जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुख दुःखेषु तथा मानापमानयो ज्ञान विज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रिय युक्त इत्युच्यते योगी समलोष्टा समकाञ्चन सुहन्मित्रायुदासीन मध्यस्थ द्वेषबन्धुषु साधुष्वपि च पापेषु सम्बुद्धि विशेष्यते योगी युञ्जीत सततमात्मानं रहसि स्थित एकाकी यत चित्तात्मा निराशीर परिग्रह सुखे देशे प्रतिष्ठाप्य स्थिरमासन्मात्मनः नाप्तु शीतं नाति नीचं जयलाजिन कुशोत्तरम् तत्त्वेकाग्रं मनः कृत्वा यच्चित्तेन्द्रिय क्रिया उपवेश्यासने युञ्ज्यादुग्मात्मा विशुद्धये समं कायशयो ग्रीवं धारणच्चलं स्थिर सम्प्रेक्ष्य स्वं दिशश्च नवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम यमच्चित्तो युक्त आसीत् मत्परः युञ्जनेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमां मत्संस्थामधिगच्छति नातसतस्तु योगोऽस्ति न चैकान्त मनस्रतः न चाति स्वप्नशीलस्य जागृतो नैव चार्जुन युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनीतं चित्तमात्मन्नेवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो निघ्नते सोपमा स्मिता योगिनो यच्चित्तस्य युञ्जतो योगमात्मनः यत्र परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यतद्बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा च परं लाभं मन्यतेनाधिकं तत् यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगवियोगं योगसङ्गितं निश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा संकल्प प्रवाहं कामास्तत्त्वा सर्वान् शेषत मनसेवेन्द्रियग्रामं विनियम्य समन्तत शनैः शनैः परमेत् बुद्धया तिथि गृहीतया आत्मसंस्थं मनः कृत्वा न तदपि चिन्तयेत् यतो यतो निश्चरति मनः चञ्चलमस्थिरं ततस्ततो नियम्येत् तात्मन्येव वशं नयेत् प्रशान्तमनसं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतं कल्मषम् युञ्जनेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शमत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजते तत्त्वमास्थिता सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मपन्नेन सर्वत्र समं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः सा मे मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायुरिव सुदुष्करम् श्रीभगवान् उवाच असंशयं महाबाहो मनोदुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंशयात्मना योगो दुष्प्राप इति मे मति वश्यात्मना तु यत्ता शक्यो वाप्तुमुपायतः अर्जुन उवाच अति सद्यो तो योगाचलितमानस प्राप्य योग संसिद्धिं कामगतिं कृष्ण गच्छति तच्चिन्नो भयविभ्रष्टा छिन्ना भ्रमिर्नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपति एतन्मे संशयं कृष्ण छेतुमर्हस्य शेषतः तदन्य संशयस्याश चेता न युपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकानुषित्वा शाश्वती समा सुषिणां श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्वि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यते च ततो भूय संसिद्धो गुरुनन्दन पूर्वाभ्यासेनैव तेनैव ईयते यावशोऽपि स जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नादतमानस्तु योगी संशुद्ध किल्बिषनेक जन्म संसिद्धः सतो याति परां गतिं तपस्वी भवेदधिको योगी ज्ञानिभ्योऽपि मदोऽधिकः कर्म्यभ्यासचितिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मतः ओम तत्सृति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठोऽध्यायः श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम ओम सप्तमो अध्याय श्री भगवान उवाच मय्या सत्यमनः पार्थ योगं युञ्जन् मदाश्रय असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्धत्ति सिद्धये यत्तामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो अनिलो वायु खण्डनो बुद्धिरेव च अहङ्कारम् इति यं मे भिन्ना प्रकृतिरष्टधा अपरिमित संज्ञां प्रकृति विद्धि मे परां जीवभूतां महाबाहो येदं धारते जगत् एतद्विनीनि भूतानि सर्वाणि इत्युपधारयाहं कृतस्नस्य जगतः प्रभुः
प्रलयस्तदा मत परतरं नाम यत्किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽमप्सि कौन्तेय प्रकाश्मि सति सूर्यो प्रणव सर्ववेदेषु शतखे पौरुषं निषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिमतामस्मि तेजस्विनामहं बलं बलवतां चाहं कामराग विवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये च सात्विका भावा राजसास्तामसाश्च ये मत्ते वेत्ति तान् विद्धि न त्वहं तेषु ते मयि त्रिविगुणमयी भारगर्भीजर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् देवी एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा मायया बृहदज्ञाना आसुरं भावमाश्रितः चतुर्विद्या भगन्ते मां जना सुकृतिनो अर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्ति विशिष्यते प्रियो हि ज्ञानिनोत्यर्थमहं स च मम प्रिय उदारा सर्व एवेते ज्ञानित्वात्मेव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहुनां जन्मनामन्ते ज्ञानमां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः अहमस्ते तज्ज्ञाना प्रपद्यन्ते अन्यदेवता तं तं नियमास्थाय प्रकृत्या नियता स्वया यो यो यां तमिं भक्तः सद्वार्थितुमिच्छति तस्याचलां श्रद्धां तामेव विदिताम्यहं सतया सद्या युक्तस्याराधं निहते लप्ते च तत् कामान् मय्येव विहितान् हितान् अन्तवत्तु फलं तेषां तद्गल्पमेतेषां देवान् देवयजो यान्ति तद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धय परं भावमजानन्तो मम वयमनुत्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं न विजानाति लोको मामजमव्ययम् वेदाहं सम्पीतानि वर्तमानानि च न भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्रेण ब्रह्ममोहेन भारत सर्वभूतानि सर्वमोहं सर्गे यान्ति परन्तप येषां तन्तगतं पापं जनानां पुण्यकर्मणां ते दन्दमोहनिर्मुक्ता भजन्ते मां दृढव्रता जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृतस्नमध्यात्मं कर्म चाखिलं साधुभूतादिदेवं मां साधुयज्ञं च ये विदुः प्रयाणकाले अपि च मां ते विदुः युक्तचेतस ॐ तस्येति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानविज्ञानयोगो नाम 7मो अध्यायः श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम ओम अष्टमो अध्याय अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदेवं किमुच्यते अधियज्ञ कथं को अत्र देहे अस्मिन् मधुसूदन प्रयाणकाले च कथं केयोऽसि नियतात्मभिः श्रीभगवान् उवाच अक्षरं ब्रह्म परम स्वभावो अध्यात्ममुच्यते भूतभावोद्भव करो विसर्ग कर्म संगीत अधिभूतं छरो भाव पुरस्सादिदेवतम् अधियज्ञोऽहमेवात्र देहे देवृताम्बर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवेति कौन्तेय सदा तद्भावभाविता तस्मात् सर्वेषु कालेषु मामनुस्मर्युद्ध च मय्यर्पितमनो बुद्धिः मामेवेस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारमरोनीया समनुस्मरेद्य सर्वस्य धातारं चिन्त्य रूप मादित्यवर्णतं स परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तयोगबलेन चैव ध्रुवो मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् तदक्षरं वेदविदो विदन्ति विशन्ति यद्यतो वीतरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरूपिजय मूर्ध्याध्यात्मनः प्राण मास्थितो योगधारणाम् ओम इत्येकाक्षरं ब्रह्म व्याहरान् माम् अनुस्मरन् यः प्रयाति तजन्देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयं शाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवान् लोका पुनरावर्तिनो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सह ते पर्यन्तमर्यद्ब्रह्मणो विदुरात्रिं युगसहस्रान्तां ते अहोरात्रविदो जना अव्यक्तादव्यक् सर्वापवक्त्य हरागमे रात्रागमे प्रलीयन्ते तत्रैवाव्यक्तसङ्घके भूतग्राम स एवायं भूत्वा भूत्वा प्रलीयते रात्रागमे औष पार्थ प्रपत्य हरागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्तात् सनातन यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तो अक्षरित्युक्तस्तमाहु परमां गतिं यं प्राप्य न निवर्तन्ते तथाम परमं मम पुरुषः स परः पार्थ भक्त्या लभस्यन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वानावृत्तिमावृतं चेद योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निज्योतिर्हः शुक्लखण्डमाशा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रि तथा कृष्णखण्डमाशा दक्षिणायनं तत्र चन्द्रमसं ज्योति योगी प्राप्य निवर्तते शुक्लकृष्णे गति योते जगतः शाश्वते मते एकया यातयनावृत्ति मन्यया वर्तते पुनः नैते स्थिति पार्थजानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुनः वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रतिष्ठम् यतेति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ओम तस्येति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्मयोगो नाम 7मो अध्यायः श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम 8मो अध्यायः श्रीभगवान् उवाच इदं तु ते गौतमं प्रवक्ष्यामः श्रूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षस्य शुभात्
राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं शुशुभं कर्तुमव्ययम् अश्रद्धाना पुरुषाधरं स्याश्च परन्तप प्राप्य मां निवर्तन्ते मृत्यु संसार वर्तमनि मया तत्मिदं सर्वं जगद्व्यक्तमूर्तिना मतस्थानि सर्वभूतानि न चाहं तेषवस्थित न च मतस्थानि भूतानि पश्य मे योगमेश्वरं भूतभिन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायु सर्वत्र भूमहान् तथा सर्वाणि भूतानि मतस्थानीत्युपधारयः सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादो विसृजाम्यहं प्रकृतिं समवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृतस्नमवशं प्रकृते वशात् न च मां तानि कर्माणि निधनन्ति धनं देह उदासीन वदासीनम् अशक्तं तेषु कर्मसु मया दक्षिण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अजानन्ति मां मूढा मानुषं तनुपाश्रितं परं भावमजानन्तो मम भूतः महेश्वरम् मोहभाषा मोहकर्माणो मोहज्ञाना विचेतस राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं स्थितः महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिता भजन्ति नन्यवंशो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तु मां यतन्तश्च दृढव्रता नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चापयन्ये यजन्तु माम् उपासते कत्वेन पृथक्त्वेन भवता विश्वतो मुखम् अहं प्रकुरहं यज्ञस्वदामहं मौषधं मन्त्रोऽहममेवाज्य महमग्निरहं हुतम् पितामहश्च जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्साम यजुरेव च गते भर्ता प्रभु साक्षी निवास शरणं सुहृत् प्रभव प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षं निर्गुणामित सृजामि च अमृतं चैव मृत्युश्च सत्सच्चाहमर्जुन ते विद्यामां सोम पापूत पापायोग्यरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोका मत्शान्ति दिव्या दिवि देव भोगान् ते त्वं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन् गतागतं कामकामा लभन्ते अनन्या चिन्तयन्तो मां ये जनाः परिपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ये अपि अन्यदेवताः भक्त्या यजन्ते श्रद्धयान्विता ते अपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्प्रेणातश्च वन्दिते यान्ति देवता देवान् पितृयान्ति पितृविता भूतानि यान्ति भूतेजा यान्ति मध्याजिनोऽपि माम् पत्रं पुष्पं फलं पेयं यो मे भक्त्या प्रयच्छति तदहं भक्तिप्रयतमस्यामि प्रेतात्मनः यत् करोषि यस्नासि यज्जुहोषि यदासि यत् पश्यसि कौन्तेय तत् कुरुस्व मदर्पणं शुभाशु फलेरेवं मोक्षसे कर्मबन्धने संन्यासयोगयुक्तात्मा विमुक्तो मामुपैस्यसि सम्मोहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रिय ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो वस्ते मामनन्यभाक् साधुरेव समन्तव्य सम्यग् व्यसितो हि स शीघ्रं भवतु धर्मात्मा शश्वशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित्य येऽपि शुपापयोनयः स्त्रियो वेश्यास्तथा शूद्रास्तेऽपि यान्ति परां गतिम् किन्तु नर्ब्राह्मणा पुण्या भक्त्या राजस्थिता नित्यं सुखं लोकमिमं प्राप्य भजस्व मां मन्मनः भव मद्भक्तो मत्याजि मां नमस्कुरु मामेवेश्वरि युक्ते त्वमात्मानं मत्परायण ओम तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्यो नाम नवमो अध्याय श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम ओम दशमो अध्याय श्रीभगवान् उवाच भूय एव महाबाहो शृणु मे परमं वच यत्तेऽहं प्रियमाणाय वक्ष्यामि हितकाम्यया न मे विदुषुर्गमा पदयं न महर्षयो मादिहि देवानां महर्षिणां च सर्वशः यो मां यम्नादिं च वेत्ते लोकमहेश्वरम् असम्मूढ समदर्येषु सर्वपापे प्रमुच्यते बुद्धिज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिस्तपोदानं यशो यश भवन्ति भावा भूतानां मतैव पृथग्विधा अस्य सप्तपूर्वे चत्वारि मनवस्तुता मद्भावा मानसा जाता येषां लोकै महाप्रजा एतां विभूति योगं च मम यो वेत्ति तत्त्वतः सोऽविकं तेन योगेन युज्यते नात्र संशयः अहं सर्वस्व परिवेकृत्य सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भाव समन्वितः मच्युता मद्गतप्राणा पूजयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सतन्ति युक्तानां वस्तां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थमहं ज्ञानगन्तमः नाश्यामि आत्मभावस्तु ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यवादिदेवमजं विभुम् आहुस्वामिश्य सर्वे देवर्षि नारदस्तथा असितो देवलो व्यास स्वयं चैव ब्रह्मीषिमि सर्वमेतदिदं मन्ये यन्मां वत्सि केशव नहि ते भगवन् व्यक्तिं विदुर्देवान् दानवः स्वयमेवात्मनात्मानं वित्थत्वं पुरुषोत्तम भूतभावं भूतेश देवदेव जगत्पते भक्तिमर्हस्य शेषेण दिव्यात्मविभूतया याभिः विभूतिर्लोकान् निमास्त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तयसि भगवन् मया विस्तरेणात्मनो योग विभूतिं च जनार्दन तद्भूय कथय तृप्तेः सिंहतो नास्ति मे अमृतं श्रीभगवान् उवाच अन्ते कथयिष्यामि दिव्यात्मविभूतया प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताश स्थितः अहमादिश्य मध्यं च भूतानामन्त एव च आदित्यानाम् अहं विष्णु ज्योतिषां रवि अंशुमान् मरीचिमैतामस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदो अस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना
उत्तरासंतरश्चास्मि वित्तेषोक्षरक्षसां वसुनां पावकश्चास्मि मेरुशिखं नामहं पुरुषां च मुख्यं मां विद्धि पार्थव्यहस्ततेन सेनानि नामहं स्कन्दः सरसामस्मि सागरः महेश्वरां हृदयां गिरामश्चेतमक्षरं यज्ञानां जपयज्ञेऽस्मि स्थावराणां हिमालयं श्वत्थः सर्वेक्षाणां देवर्षिणां च नारदो गन्धर्वाणां चित्ररथो सिद्धानां कपिलो मुनिः उच्चैःसर्वशमस्यानां विद्यमानिते बलम् एवावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानां अहं वज्रं दिनुनामस्मि कामधूते गजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणोयादिसामहं पितॄणामर्यमा चास्मि यमतामहं प्रह्लादास्मि दैत्यानां कालकलयतामहं मृगाणां च मृगेन्द्रोऽहं वेणुतेयश्च रक्षिणां पवनपर्वतामस्मि रामसस्यपितामहं जसानां मकरश्चास्मि सूरसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहम् अर्जुन अध्यात्मविद्याविद्यानां वादप्रवक्तामहम् अक्षराणां कारोऽस्मि गन्धसामसिकश्च अमेवाक्षयकालो धाताहं विश्वतोमुखः मृत्युसर्वहरश्चाहं निर्भयस्य भविष्यतां कीर्ति श्रीवाक्षनारीणां स्थिति मेधातिथि च मां देवतां तथा साम्नां गायत्री छन्दसामहम् आसानामाक्षिषो अहो ऋतूनां कुसुमाकरः पीतं शल्यतामस्मि तेजस्तेजस्विनहमहं जयोऽस्मि वैशायोऽस्मि सत्वं सत्ववतामहं ऋषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयो मुनीनां भयं व्यास कविनां मुष्णाकरे दण्डोदण्डतामस्मि नीतिरस्मि गिरिसितां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन भगवस्ति विना यस्यान्मया भूतं चराचरम् नान्तोऽस्मिन् दिव्यानां विभूतीनां परं तप एषुद्देशितः प्रतो विभूतो विस्तरो मया यद्विभूतिमतस्त्वं श्रीजितिरेवा तत्त्वदेवावगच्छत्वं मन्त्रिजो अशशम्भवम् अथवा वैनतेन किं ज्ञातेन तवादिन विश्वयामिदं पितस्मैः मेकांशेन स्थितो जगत् ॐ तत्सीति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम 10मो अध्यायः श्रीकृष्ण शरणं नमः श्रीकृष्ण शरणं नमः श्रीकृष्ण शरणं नमः ओम अथर्वणाध्याय अर्जुन उवाच अनुग्रहाय परमं देवमध्यात्मसंहितं यत्प्रयुक्तं तस्तेन मुहुवयं यत्तो नमः भवापयो हि भूतानां सुते विस्पर्शो मया तत्त्वतो कमलपत्राक्ष महात्मैनपि चावयम् एवमेतत् तथा तत्त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमेश्वरं पुरुषोत्तमं मन्यसे यदि तच्चक्यं मया दृष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयामात्मानमव्ययम् श्रीभगवान् उवाच पश्य मे पार्थ रूपाणि सहस्रश नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्चादित्यावसुन्दुद्रानश्विनो मरुतस्थिता बहुम्य दुष्टपूर्वाणि पश्चाश्चर्याणि भारत एकस्तं जगत्कृतस्नं पश्चात् सचराचरं मम देहे गुडाकेश यच्चाम द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुमनेनैव चक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमेश्वरं संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरि दर्शयामास पार्थाय परमं रूपमेश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोदतायुधं दिव्यमालं वैधवं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवमनन्तं विश्वतोमुखं दिवि सूर्यसहस्रशरीरैर्दीप्तपदुत्थिताय दिवाशतिशीर्षा साद्वास्तस्य महात्मनः तत्रैकस्थं जगत्कृतस्तं द्वैभक्तमनेकदाक्षय देवदेवस्य शरीरे पाण्डवस्तथा ततः स विस्मयाविष्टो हिष्टरूमा धनञ्जय प्रणम्य शीर्षा देवं कृताञ्जलिर्भासते अर्जुन उवाच पश्यामि देवास्तव देव देहे सर्वास्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्तमृश्रेष्ठ सर्वानुरङ्गाश्च दिव्यान् अनेकबाहुदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप क्रीटिनं गदिनं च पूर्णं च तेजोराशिं सर्वतोदीप्तिमन्तं पश्यामि त्वां वेणुरीक्षं समन्तादित्यानलार्काधुतिं प्रमेयम् त्वमक्षरं परमं वेदितव्यं तमस्य विश्वस्य परं निधानं तं वय शाश्वत धर्मभोक्ता सनातनस्तं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यमनन्तबाहुं शशिशूरनेत्रं पश्यामि त्वां विप्रहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं तदेकेन दिशश्च सर्वादिश्वाभूतं रूपमुग्रं तदेदं लोकत्रयं प्रविथितं महात्मन् अमीहि त्वां दुर्शङ्गा विशन्ति केचिद्विता प्राञ्जलयो विनन्ति स्वस्ति त्वां महर्षि सिद्धसङ्गा स्वन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वशवो च साध्या विश्वे अश्विनमरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ति त्वां विस्मिताश्चैव सर्वे रूपं महति बहुवक्त्रनेत्रं महाबाहो बहुबाहुरुपादं बहुदरं बहुदुष्टाकरालं दृष्ट्वा लोकः प्रवितास्तथाहम् नभस्पृशं दीप्तमनेकवर्णं व्याताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रवितान्तरात्मा धृतिं न विन्दामि शमं च विष्णु दिष्टां करालानि च ते मुखानि दिष्टेरुकानालमसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्रा सर्वे जहेवावनिपालसंगे भीष्मो द्रोणासूतपुत्रस्तथा सो सहस्मदीये रतियुधमुखे भक्तानि ते त्वरमाणा विशन्ति दिष्टां करालानि भयानकानि केचिद्विलग्ना दर्शनान्तरेषु सन्दृश्यन्ते चूडितरुत्तमाङ्गे तथा नदीनां भवम्बुवेदा समुद्रमेवाभिमुखा द्रवन्ति तथा त्वामेन लोकवीरा विशन्ति भक्तानभिः ज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोकाः स्वापि भक्तानि समृद्धवेगा लीलीयसे ग्रसमानः समन्ता लोकान् समग्राद्वज्लोज्ज्वलद्भिः तेजोभिरापूर्यजगत्समग्रं भासस्तवोग्रा प्रतपन्ति विष्णु आख्याहि मे को भो अनुप्रभूतो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवान् उवाच
कालो अश्नीलोक्षयकृत प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः पितुः पितः न भविष्यन्ति सर्वे ये अवस्थिता प्रत्ययनिकेषु यथा तस्माकमुत्तिष्ठ यशो लभस्व जित्वा सत्सिन्धुरक्षराज्यं समृद्धम् मये वेतनिहिता पूर्वमेव निमित्तमात्रं भवसव्यसाचिं द्रोणं च भीष्मं च यदथं च कर्णं तथा ज्ञानपि योधवीरान् मया हता स्वं हिमावतिष्ठा युद्धश्चितासि रणे सपत्नान् संजय उवाच एतशुत्वा वचनं केशवस्य कृताञ्जलिरेतमहना किरीटी नमस्कृत्वा भूय एवाह कृष्णं सद्दग्धं भीत प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकृत्या जगत्प्रहस्य तनरुज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सितसङ्घा तस्मात् तेन मेरं महात्मं गरीयसे ब्रह्मणोऽप्यादिकत्रेणन्त देवेश जगन्निवास त्वमक्षरं सत्सतत्परं यत् त्वमादिदेव पुरुषः पुराण त्वमस्य विश्वस्य परं निधानं वेदासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुयमो अग्निवरुण शशाङ्क प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते अस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादत पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वानन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्व सखेति नत्वा भस्मं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यत्सावः सार्थं सत्कृतोषि विहारशय्या सम्भोजनेषु एकोऽद्वाप्यच्युतस्य समक्षं रक्षामयैकामहमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुवर्यान् न तत्सम्मोषते वैदिकतितोऽन्यो लोकत्रये प्रतिम प्रभाव तस्मात् अनन्यतनिथाय कायं प्रसादये त्वामहमीशमीड्यं पितैव पुत्रश्च सखेव सख्यो प्रिय प्रियाया हर्षितैव शोभम् अदृष्टपूर्वं हृष्टोऽस्मि दृष्ट्वा भयेन च प्रविथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तमिच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रभावो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यम् यन्मे तदन्नेन न दृष्टपूर्वं न वेदयज्ञाध्ययनेन दानेन च क्रियावेन गतो विरुग्रे एवं रूपः शक्यहं निर्लोके दृष्टुं तदन्येन कुरु प्रवीरे माते यथा माज विमूढभावो दृष्ट्वा रूपं घोरदृढं ममेदं वपेतभूतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्तथुत्वा स्वकं रूपं दर्शयामास भूय आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्यर्पुर्महात्मा अर्जुन उवाच दृष्टिविदं मानुषं रूपं तत्क्षम्यं जनार्दन इदानीमस्मि संवृता शशितात् प्रकृतिं गता श्रीभगवान् उवाच सुदूरदर्शमिदं रूपं दृष्टवानसि मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिण नाहं वेदेन तपसा न दानेन न चेज्जया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्यमेवं विदो अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म किं मत्परमो मद्भक्तः सङ्गवर्जितः निर्वेदः सर्वभूतेषु यः स मामेति पाण्डव ओम तस्सैति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपदर्शन योगो नाम एकादशो अध्याय श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम ओम अध्याय अर्जुन उवाच एवं सकलयुक्ता ये भक्ताः स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः श्रीभगवान् उवाच मय्यावेश्य मनो ये मां युक्ता उपासते श्रद्धया परते दास्ते मे युक्ता तमामथा ये चक्षुर्मनिर्देशमव्यक्तं पर्युपासते सर्वत्र गं चिन्त्यं च कूटस्थमचलं ध्रुवं संनियम्येन्द्रियग्रामं सर्वत्र सम्बुद्धय ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः क्लेशोऽधिकर्षतेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिः दुःखं ते हिवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परान् अन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशे चेतसाम् मय्येव मन आगस्व मयि बुद्धिं निवेशय निवश्यसि मय्येव अतो धर्मं न संशय अच्छित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिषाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मद्दत्तमपि कर्माणि कुर्वन् सिद्धिमवापश्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमासितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान् श्रेयो हि ज्ञानं व्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागात् शान्तिरनन्तरम् अदेष्टा सर्वभूतानां मत्र करुण एव च निर्ममो नरिहङ्कारः सन्दुःखः सुखक्षमी सन्तुष्टः सततं योगी यतात्मादिं निश्चय मय्यर्पितमनो बुद्धिः मद्भक्तः समे प्रिय यस्मानो द्विस्ते लोको लोकानो द्विस्ते च यः सामर्सभयोद्वेगे मुक्तो यः स च मे प्रिय अनपेक्ष्य शुचिदक्ष उदासीनो गत्वतः सर्वारम्भ परित्यागी यो मद्भक्तः समे प्रिय यो न हिष्टि न द्वेष्टि न शोचति न काङ्क्षति शुभाशु परित्यागी भक्तिमान्यः समे प्रिय समसत्त्वः च मित्रे च तथा मानापमानयो शीतोष्णसुखदुःखेषु समसङ्गः विवर्जितः तुल्यनिन्दास्तुति मौनी संतुष्टो येन केनचित् अनिकेतः स्थिरमति भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धानां मत्परमा भक्तास्ते अतीव मे प्रियः ओम तस्सैति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशो अध्याय श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम ओम श्री परमात्मने नमः।
श्री कृष्ण शरणं मम श्री कृष्ण शरणं मम श्री कृष्ण शरणं मम। अत्रयोदशोऽध्यायः। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्य विधीयते तद्वेति तं प्राहुः क्षेत्रज्ञमिति तद्विद। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयो ज्ञानं यतच ज्ञानं मतं मम। तच्छेत्रं यत् यादृक् च यद्विकारि यतश्च यत् स च यो प्रभावश्च तत्समासेन मे शृणु। ऋषिभिः बहुधागीतं छन्दोभिः विविधे पृथक् ब्रह्मसूत्रपदश्चैव हेतुमद्भिः निश्चिते। महाभूतानहङ्कारो बुद्धिर्व्यक्तमेव च इन्द्रियाणि दशकं च पञ्चचेन्द्रियगोचरा। इच्छा द्वेष सुखं दुःखं संवातश्चेतनाधिति। एतं क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वा मदम्बित्वा महिंसा शान्तिराजर्वम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रह। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। असक्तिरं विस्वङ्ग पुत्रदार गृहादिषु नित्यं च संक्षिप्तत्वमिष्टानिष्टोपप्रतिषु। मयि चानन्ययोगेन भक्तिरव्यविचारिणी विविक्तदेशसेवित्वमर्ति जैन संसदि। अध्यात्मज्ञान नित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् ज्ञानं यदते अन्यथा। ज्ञेयं यत् प्रवक्ष्यामि यज्ज्ञात्वामिति न श्नुते। अनादिमत्परब्रह्म न सरं न सदुच्यते। सर्वतः पाणिपायं तत्सर्वतो अक्षरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं जगदिच्छेव निर्गुणं गुणभोक्तृ च। बहिरन्तश्च भूतानां चरं चरमेव च सूक्ष्मत्वादविज्ञेयं दूरस्थं चान्तिके च तत्। अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभूत च तज्ज्ञेयं रसिष्णु प्रविष्णु च। ज्योतिषामपि च ज्योतिस्तं स परमुच्यते। ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चेतं समासतो मद्भक्त्या तद्विज्ञाय मद्भावायोपपद्यते। प्रकृतिं पुरुषं चैव विद्यमादि उभावपि विकाराश्च गुणाश्चैव विद्धि प्रकृति संभवान्। कार्यकरणकृत्यत्वे हेतु प्रकृति उच्यते। पुरुषेषु दुःखानां भोक्तृत्वे हेतु उच्यते। पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसंगोऽत् सत्सदयोनिजन्मसु। उपद्रष्टानुबन्ता च भर्ता भोक्ता महेश्वर परमात्मेति चाप्युक्तो देहे अस्मिन् पुरुषः परः। य एवं वेति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयो अभिजायते। ध्यानेनात्मनि पश्यन्ति केचिदात्मानम् आत्मनः अन्ये साखेन देवेन कर्मयोगेन चापरे। अन्ये त्वेवं जानन्त श्रुत्वा नेभ्य उपासते ते अपि चातिरन्तेव वृत्तिं सुखीपरायण। यावत् सञ्जायते किञ्चित् सत्वं स्थावर जंगमं क्षेत्र क्षेत्रज्ञ संयोगा तद्विधि भरतर्षभ। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत् स विनश्यन्तं य पश्यति स पश्यति। समं पश्यन् हि सर्वत्र संवस्थितमीश्वरं न हिनस्यात्मनात्मानं ततो याति परां गतिम्। प्रकृते च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानं कर्तारं स पश्यति। यथा भूतपृथग्भावमेकस्थमनुपश्यति तदेव च विस्तारं ब्रह्म सम्पद्यते तदा। अनादित्वा निर्गुणत्वात् परमात्मायम् अव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वगतं सूक्ष्मादाकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते। यथा प्रकाशयत्येककृतस्तं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृतस्नं प्रकाशयति भारत। क्षेत्र क्षेत्रज्ञयोरेव मन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुयान्ति ते परम्। ओं तत्सेति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभागयोगो नाम त्रयोदशो अध्यायः। श्री कृष्ण शरणं मम श्री कृष्ण शरणं मम श्री कृष्ण शरणं मम। ओम श्री परमात्मने नमः। अथ चतुर्दशो अध्यायः। श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गता। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्वेऽपि न प्रजायन्ते प्रलये न व्यथन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति यः तासां ब्रह्म महद्योनिरहन्ति च पदा पदा। सत्त्वं रजस्तमः इति गुणा प्रकृतिसम्भवः विद्यन्ति महाबाहो देहे देहिनम् अव्ययम्। तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनोमयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनां। तस्मात् ज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत। सत्वं सुखे संजयति रजः कर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत। रजस्तमश्चाभिभूय सत्वं भवति भारत। रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा। सर्वद्वारेषु देहे अस्मिन् प्रकाशोपजायते ज्ञानं यदा तदा विद्यात् दिव्यदं सत्वमित्युत। लोभः प्रवृत्तिरारम्भः कर्मणां शमः स्पृहा रजस्य तानि जायन्ते विवृते भरतर्षभ। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्य तानि जायन्ते विवृते कुरुनन्दन। यदा सत्त्वे प्रवर्धेतु प्रलयं याति देहभृत तदेतं विदां लोकान् अम्लान प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रलीनस्तमसि पुण्योनिषु
जायते कर्मण सुकृतस्याहु सात्विकं निर्मलं फलं रजसस्तु बलं दुःखं ज्ञानं तं सफलं सत्त्वात् संजायते ज्ञानं रसोऽलोभैव च प्रमादमोहो तमसो भवतो अज्ञानमेव च उदर्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसः जगन्निगुणवृत्तिस्था अरो गच्छन्ति तामसः नान्यं गुणेभ्यः कर्तारं यदा दष्टानुपश्यति गुणेभ्यश्च परं वेति मद्भावं सो अधिगच्छति गुणानेतानतीत्य इंदेहि देह समुद्भवान् जन्म मृत्यु जरा दुःखे विमुक्तो अमृतमश्नुते अर्जुन उवाच कैलिंगे श्रीगुणानेतानतीतो भवतो प्रभो किमाचार्य कथं चेता श्रीगुणानति वर्तते श्रीभगवान् उवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न वेष्टि सम्प्रवृत्तानि न निर्वृतानि काञ्चति उदासीन वदासीनो गुणेन विचाल्यते गुणावर्तन्ते इत्येव यो अविष्टति निन्दते सन्दुःख सुख स्वस्थ संलोष्टा संकाञ्चन तुल्य प्रिया प्रियो धीरस्तुल्य निन्दात्म संस्कृति मानापमानयोस्तुल्यो मित्रारिपक्षयो सर्वारम्भ परित्यागी गुणातीतः स उच्यते मां च यो अव्यभिचारेण भक्तियोगेन सेवते सगुणान् संस्थितेतां ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् मृतस्य वरिष्ठस्य च शाश्वतस्य च धर्मस्य सुखस्य कान्तिकस्य च ओम तस्सैति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभागयोगो नाम चतुर्दशोऽध्यायः। ओम श्री परमात्मने नमः। श्री कृष्ण शरणं मम, श्री कृष्ण शरणं मम, श्री कृष्ण शरणं मम। पंचदशोऽध्यायः। श्री भगवान् उवाच उदर्मीलमल शाखं स्वप्नं प्राहुरव्यं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अतश्च धर्मं प्रस्तास्तस्य शाखा गुणप्रवृद्धा विषय प्रवाला अधश्च मूलान् अनुसन्ततानि न कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिञ्च सम्प्रतिष्ठा अश्वत्थमेन सुविरूढमूल न सङ्गशस्त्रेण दृढेन छित्त्वा यतः पदं तत्मार्गितव्यं यस्मिन् गता न निवर्तन्ति भूय तमेव जाद्यन्तो सम्प्रपद्ये यतः प्रवृत्ति प्रसिता पुराणि निर्माणमोहाजिति सङ्गदोषा अत्यापनित्या विनिवर्तकामा द्वन्द्वे विमुक्ता सुखदुःखसङ्गे गच्छन्ति मूढा पदमवयन्त तद्भासयतेषु येन शशाङ्केन पावक यद्गत्वा न निवर्तन्ते तद्धाम परमं मनोवांसो जीवलोके जीवभूतः सनातन मनः कष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यत्याप्युत्क्रामतीश्वरः विहत्वेतानि शय्याति वायुगन्धानि वाशया श्रुतं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठायं मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुष यतन्तो योगिनश्चैनं पश्यन्ति आत्मन्यवस्थितं यतन्तो अप्रकृतात्मानो नैनं पश्यन्ति चेतसः यदादित्यगतं तेजो जगद्भासयते अखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विधिमामकम् घामाविश्च च भूतानि धारयाम्यहमोजसा तूष्णानि चौषधि सर्वासमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणापान समायुक्तो पञ्चामन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मता स्मृति ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तप्रज्ञे दविदेव चाहं स्वामिनो पुरुषो लोके सरसाक्षर एव च सर्वाणि भूतानि कूटस्थो अक्षर उच्यते उत्तमः पुरस्त्वन्यः परमात्मेति उदाहृत यो लोकत्रयमाविश्य विवर्तते ईश्वरस्मात् अक्षरमतीतो अहमक्षरादपि चोत्तम अतोऽस्मि लोके वेदे च पतितः पुरुषोत्तम यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद्वजति मां सर्वभावेन भारत इति गौतमं शास्त्रमिदमुक्तं मया नघ एतद्विद्वा बुद्धिमान् स्यात् उत्कृत्यश्च भारत। ओम तस्सैति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पञ्चदशोऽध्यायः। श्रीकृष्ण शरणं मम, श्रीकृष्ण शरणं मम। ओम श्री परमात्मने नमः। षोडशोऽध्यायः। श्री भगवान् उवाच अभयं सत्त्वसंशुद्धि ज्ञानयोग व्यवस्थिति दानं दमश्च यज्ञश्च स्वाध्यायस्तप आलवम् अहिंसा सत्यम क्रोधः त्यागः शान्तिरपैशु दया भूतेषु लोलुप्तं दर्वं हीरचापलम् तेज क्षमातिथि शौचं द्रोहो नाति मामिता भवन्ति सम्पदं देवी मरिजातस्य भारत दम्भो दर्पोऽभिमानस्य क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं देवी सम्पद्विमोक्षाय निबन्धयासुरी मता मासु च सम्पदं देवी मरिजातोऽसि पाण्डव द्वौ सर्गे लोके अस्मिन् देव्यासुर एव च देवो विस्तर्ष प्रोक्त आसुरं पार्थ मे शृणु वृत्तिं च निवृत्तिं च जनान् विदुरासुरः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यं प्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्पर सम्भूतं किमन्ते कामहेतुकम् एतां दृष्टिमवस्पभ्य नष्टात्मानो अल्पबुद्धयः प्रभवन्त्युग्रकर्माणो क्षयाय जगतो अहिता कामाश्रित्य दुष्पूरं दम्भमान मदान्विता मोहात् गृहीत्वा सद्ग्राहा न प्रवर्तन्ते अशुचिव्रतः चिन्ताम परमेयां च प्रलयान्तामुपाश्रितः कामोपभोग परमा एतावत् निश्चिता आशापाशते भर्ता काम क्रोध परायण इर्हन्ति काम भोगार्था मन्यायेनार्थ संचया इदमदयमया लब्धमिमं प्राप्स्ये मनोरथम् इदमस्तिदं मे भविष्यन्ति पुनर्धनम् अशुमया हतः शत्रुः निश्चये चापरानपि ईश्वरो अहमहं भोगी सिद्धो अहं बलवान् सुखी अरयो अभिजन्वानस्मि कोऽन्योऽस्ति सतिशो मया यक्षे दास्यामि नोदिश्य इति ज्ञानविमोहिता
अनेक चित विभ्रांता मोहजाल समाविता प्रशक्ता काम भोगेषु पतन्ति नरके असुचो आत्मसंभाविता स्तब्धा धम्मानां मदान्विता जिदन्ते नाम यज्ञेस्ते मदम्बेन विधिपूर्वकम् अहंकारं बलं दर्पं कामं क्रोधं च संसिता मामात्मपरदेहेषु प्रदिश्यन्तो अभिसूयता तानहं दिशितो क्रूरान् संसारेषु नराधमान् चितामृगस्ते मा शुभान् सुरेषु योनिषु आसुरीं योनिमापन्ना मूढात्मन् जन्मनि जन्मनि मां प्राप्य कौन्तेय ततो यान्ति अधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशम् आत्मनः कामक्रोधस्तदालोभस्तस्मात् तत्र यन्तजेत् एते विमुक्ता कौन्तेय तमोद्वारे स्त्रिभिर्नरे आचारतात्मनः सेयस्ततो याति परां गतिं यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतेन सद्सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्ये व्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ओम तस्सेति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपत्ति विभाग योगो नाम षोडशोऽध्याय श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम श्रीकृष्ण शरणं मम ओम श्री परमात्मने नमः ओम अथ सप्तदशोऽध्याय अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते सद्दयान्विता तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः श्री भगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत तमयोऽयं पुरुषो यच्छ्रद्धः स एव स सात्विका देवान् यक्ष रक्षांसि राजसा प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपोजना दम्भहंकार संयुक्ता कामराग बलान्विता कर्षयन्तः शरीरस्थं भूतग्रामं चेतसा मां चैवान्तः शरीरस्थं तान् विद्यासु निश्चयान् आहारस्त्वापि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुष्यबलारोग्य सुखकीर्ति विवर्धना रस्या स्निग्धा स्थिरा हृदया आहारा सात्विक प्रिया कट्वं लवणा तुष्ण तीक्ष्णरुक्ष विदाहिन आहारा राजसश्रेष्ठा दुःखशोकामय प्रदा यात्यामं गत्यरसम्पूतिं परसुतिं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम् अफलाकांक्षी वीर्यपि विदिदिष्टो य इच्छति यस्तुवे मे वेति मनः समाधाय स सात्विकः अभिसंधाय फलं दण्डार्थमपि छेदयत् युज्यते भरतश्रेष्ठः तं यज्ञं विधिराजसम् हीनं शिष्टानं मन्त्रहीनं दक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विज गुरु प्राज्ञा पूजनं षट्माजर्वं ब्रह्मचर्यम् अहिंसां च शारीरं तप उच्यते अनुदेवकरं वाक्यं सत्यं प्रेरितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसाद सौम्यत्वं मौनमात्म विनिग्रह भावसंशुद्धिरुक्तेत तपो मानसमुच्यते सद्यः पर्याप्तं तपस्तत्र विधं नरे अफलाकांक्षी युक्ते सात्विकं परिचक्षते सत्कारमान पूजार्थं तपोदण्डेन छेदयत् क्रियते तदिहं प्रोक्तं राजसं चलमध्रुवं मूढग्राहीणात्मनो यद्विया क्रियते तप परस्य साधनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेऽनुकारिणि देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यपि प्रत्युपहारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् अदेशकाले यद्दानं पात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातं तत्तामसमुदाहृतम् ओम तस्येति निर्देशो ब्राह्मणस्त्रिविधि स्मृतः ब्राह्मणस्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादो मृत्युदाहृत्य यज्ञदान तपक्रिया प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तदित्येन विसन्धाय फलं यज्ञतपक्रिया दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सरिते प्रयुज्यते प्रशस्ति कर्मणि तथा शब्दश्च प्रातयुज्यते यज्ञे तपसिदाने च स्थितिः सदिति चोच्यते कर्म चैव तदित्यं सदित्येव विधीयते असदयाहुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्यनो इह तस्येति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्याय ओम श्री परमात्मने नमः अष्टादशोऽध्याय अर्जुन उवाच संन्यासस्त महाबाहो तत्त्वविच्छामि वेदितुं तागश्च च ऋषिकेश पितक्केशी निसूदन श्री भगवान् उवाच काम्यानां कर्मणां न्यासं संन्यासं करो विदु सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षण त्याजं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदान तपकर्म न त्याजमिति चापरे निश्चयेन तत्र त्यागो भवत् सत्यम त्यागे हि पुरुषव्याघ्र त्रिविधः सम्प्रकृतितः यज्ञदान तपकर्म न त्याजं कार्यमेव तत् यज्ञदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि संयम त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतश्च तु संन्यास कर्मणो नोपपद्यते मोहातश्च परित्यागः सतां स परिकीर्तितः दुःखमित्येव यत् कर्म कायक्लेशबलात् चेत् स कृत्वा राजसं त्यागं नैव त्यागः फलं लभेत् कार्यमित्येव यत् कर्म नियतं क्रियते अर्जुनः संयम त्यक्त्वा फलं चैव स त्यागः सात्विको मतः न दृष्टकुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देवतां शक्यं त्यक्तुं कर्मान् शेषतः यस्तु कर्मफलत्यागी स त्यागित्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यतागिनां प्रीत्या न तु सन्न्यासिनां क्वचित् पंचतानि महाबाहो कारणानि निबोध मे शंकीर्तान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथक् विविधाश्च पृथक् चेष्टा देवं चैवात्र पञ्चमम् शरीरवाङ्गमनोधीर्यत् कर्म प्रारते नवोन्मयं वा विपरीतं वा पञ्चेते तस्य हेतवः तत्रैवं सति कर्तारः महात्मानं केवलं तु यः पश्यति बुद्धित्वा न स पश्यति दुर्मतिः यश्नाहं कृते भावे बुद्धियस्य न लिप्यते हत्वापि सैमान् लोकान् हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना कर्णं कर्म कर्तेति त्रिविधा कर्म संग्रह ज्ञानं कर्म च कर्ता च तिरेर्विधेयः उच्यते संख्याने यथा विच्छिन्नान्यपि सर्वभूतेषु येनेकं भावमवमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विधि सात्विकं पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विधि राजसम् अपि तस्मवदे तस्मिन् कार्ये सक्तं हेतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम्
नियतं संगरहितो नैराग्रेषितो कृतम् अफलप्रेप्सु कर्म यतत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजः समुदाहृतम् इदं चलं हिंसा मनुविच्य च पौरुषं मोहादारभ्यते कर्म यतत् तामसमुच्यते उक्तसंगो अनहंवादी धित्तिप्साः समन्वित सिद्धयो सिद्धयो निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फलप्रेप्सु लुब्धो हिंसात्मको असुचि हर्षशोकान्विता कर्ता राजस परिकीर्तित अविप्राप्यतः सद् सतेन स्फुटको अलस विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिरूपं दिवश्चैवं गुणतस्य विधिं शृणु प्रोच्यमानं शेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्ये भया वै बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी धर्मं धर्मं च कार्यं च कार्यमेव च अर्थावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति मन्यते तं साधुता सर्वार्थान् विपरीताश्च बुद्धि सा पार्थ तामसी धित्याया धारते मनः प्राणेन्द्रियक्रिया योगिना व्यभिचारिण्या दिति सा पार्थ सात्विकी याति धर्म कामार्थान् धृत्या धारते अर्जुन प्रसंगेन फलाकांक्षी दिति सा पार्थ राजसी या स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा दिति सा पार्थ तामसी सुखं तदानीं त्रिविधं शृणु बलपश्यव अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यतदग्रे विषमेव परिणामे अमृतोपमं तत्सुखं सात्विकं प्रोक्तं महात्मबुद्धि प्रसादजं विषयेन्द्रिय संयोग धतदग्रे अमृतोपमं परिणामे विषमेव तत्सुखं राजसंस्कृतं यदग्रे चानुबन्धे च सुखं मोहन्मात्मनः निद्रालश्च प्रमादित्थं तत्काम समुदाहृत न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदि भीष्यात् पृथ्वी गुणे ब्राह्मण क्षत्रिय विषां सूत्राणां च परन्तप कर्माणि वै भक्तानि स्वभाव प्रभवै गुणे शमोदमस्तपौ शौचं शान्तिराजैर्नैव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजोदिति दाक्ष्यं विद्ये चापि पलायनं दानमीश्वर भावश्च शात्रं कर्म स्वभावजं पिसिदो रक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शुद्धशापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धि यदा विन्दति तच्छृणु यथा प्रवृत्ति भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यच्चर सिद्धिं विन्दति मानवः श्रेयां स्वधर्मो विगुणो परिधर्मात् सुनिष्ठिता स्वभावनियतं कुर्वन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय दोषमपि न त्यजेत् सर्वारम्भाहि दोषेण धूमेनाग्निवावृता असतबुद्धि सर्वत्र जितात्मा विगतस्पृहः न कर्म सिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तोऽत्यात्मानं नियम्य च श्रद्धादिन्विस्यास्तत्त्वा रागद्वेषो विदुष्य च विविक्तसिद्धि लघ्वासी यत्त्वा कायमानस ध्यानयोगपरो नित्यं वैराग्यं समुपासित अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काञ्चति क्षमा सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामभिजानाति यावन्नश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयो मत्प्रसादात् प्राप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि संयस्य मत्पर बुद्धियोगमुपाश्रित्य मच्चितः सततं भव मच्चितः सर्वदुर्गाणि मत्प्रसादात् परिष्यसि अच्छेत्वमहङ्कारं शुष्यसि विनक्ष्यसि यदहङ्कारमाश्रित्य न योत्स्यति मन्यसे वित्ते सर्वव्यवसायस्ते प्रकृतिः स्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्य न कर्मणा कर्तुं निच्छसि यं मोहात् परिष्ये वशोऽपि तत् ईश्वरः सर्वभूतानां हृदेशे अर्जुन तिष्ठति ध्यानं सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्पश्चात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं प्रियतरं मया विनश्यते दशेषेण यथेच्छसि तथा कुरु सर्वभूतमं भूय शृणु मे परमं वच इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मम वै मद्भक्तो मध्याजि मां नमस्कुरु मामेव स्थिति सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्याज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुच इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषैव वाच्यं न च मां यो अभ्यसूयति इमं परमं गुह्यं मद्भक्तेष्व विधास्यति भक्तिमयी परां कृत्वा मामे वेश्यत् संशय न च तस्मान् मनुष्येषु कश्चिन् मे प्रियकृतम् पिता न च मे तस्मादन्य प्रियतरो भुवि अदेश्यते च इमं धर्म्यं संवादमावयो ज्ञानयज्ञेन तेनाहमिष्टस्यामिति मे मति श्रद्धावान् सूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतच्युतं पार्थ त्वेकाग्रेण चेतसा कच्चित् ज्ञानसम्मोहः नष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहः स्मृति लब्धा तत्प्रसादान् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमं श्रोषमद्भुतं रोमहर्षणं भाषप्रसादात् प्रच्युत वानित दुर्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजन् संस्मृत्य संवादमिमम् अद्भुतं केशवार्जुनयो पुण्यहिष्यामि च मुहुर्मुहुः यश्च संस्मृत्य रूपमद्भुतं हरे विस्मयो मे महान् राजन् हिष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयो भूति ध्रुवा नीति मति मम यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयो भूति ध्रुवा नीति मति मम यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयो भूति ध्रुवा नीति मति मम ओम तस्सैति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यास योगो नाम 17वाध्यायः ओम श्री परमात्मने नमः श्री कृष्ण शरणं मम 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 श्री कृष्ण शरणं मम